मुह्यन्ति तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वस्तवमत्र वस्तुशिवदं तापत्र्योन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः रुष्ट्रोर्विस्तर्चनात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः हरये नमः। कः अध्यायः 19 त्रिविक्रम कः श्लोकः? श्लोकः मन्ये षट्त्रिंशः वा अथवा 19 वा? अध्यायः 18 अष्टादशाध्यायः 35 श्लोकः इति मन्ये। 18 आम्। कृष्णे गते भगवती न अग्रिमः इति प्रचीयते अग्रिमः नवैन्द्रभिः नरदेवो अपराध्यः तं शप्तुम् अर्हति। सर्वभूत् Еще раз 36-я? षट्त्रिंशः षट्त्रिंशः На. न Нет. इत्युक्ते षट्त्रिंशः न न अग्रे एवं सत्यं तत्र अग्रे तत्र कौशिकी इति कश्चन आसीत् कथा लङ्घितम् अभूत् पूर्णतया अभूत्। अभूत् क्षम्यताम् 18 अध्यायः समाप्तः। सम्पूर्णं समाप्तः वा स्यात्। Название. एकः श्लोकः अवशिष्टः स्यात्। पद्मावती समाप्तः अध्यायः Александр пишет 45-е. Панчакчатваримшат. Александр वदति. 45 आम्. तदार्यधर्मश्च विलीयते नृणां वर्णाश्रमाचारयुतस्त्रयीमयः ततोऽर्थकामाभिः निवेशितात्मनां शूनां कपीनाम् इव वर्णसङ्करः। एवं किल? तदद्यनः पापः एवं तदेव अयमेव श्लोकः। तदद्यनः पापमुपैति अनन्वयं यन्नष्टनाथस्य पशोर्विलुम्पकाः परस्परं घ्नन्ति शपन्ति वृञ्जते पशून् स्त्रियः अर्थान् पुरदस्यवः जनाः इति शमीक ऋषिः स्वकीयपुत्रं प्रति शृङ्गं प्रति एतत् सर्वं वदति। अहो त्वया असदाचरितं यतः परीक्षित राजानम् उद्दिश्य शप्तवान् असि तत् साधुन तदद्यनः पापमुपैति तदेव उच्यते। विड्राष्ट्रं पशुरुत्सेको भ्रमरश्चेति कथ्यते इति तत्सर्वम् उक्तम्। अनन्तरम् इदानीं वदति पुनः तदार्यधर्मश्च विलीयते। न केवलं राष्ट्रविलोपननिमित्तम् अस्माकं पापं राष्ट्रे क्षोभः भवति। कुतः? यदि राजा न भवति तर्हि राष्ट्रे महान् क्षोभः। तदानीं जनाः परस्परं शपन्ति घ्नन्ति वृञ्जते पशून् स्त्रियः अर्थान् पुरदस्यवः जनाः इति उक्तम्। अनन्तरं तावदेव न पुनः तदार्यधर्मश्च विलीयते नृणाम्। अनन्तरं सर्वधर्मविलोपननिमित्तं वर्णसङ्करनिमित्तं च प्राप्तम्। सर्वधर्माणां विलोपनं भवति। कदा भवति? यदि वर्णसाङ्कर्यं जायते तर्हि
सर्वधर्मविलोपनं भवति। एवञ्च वर्णसङ्करः कुतः इदानीं जायते इति चेत् तदुच्यते तदार्यधर्मश्च विलीयते। तदा अर्थादि अपहारे सति, तदा इत्यस्य अयमर्थः, तदा अर्थादि अपहारे सति किं भवति? आर्यधर्मः श्रेष्ठधर्मः, यज्ञादीनाम् आचरणं, तपःकरणम्, अध्ययन अध्यापनादि व्यवस्था इत्यादि आर्यधर्मः। अनन्तरं त्रयीमयः वेदप्रतिपाद्यः अयम् आर्यधर्मः। आर्यधर्मश्च विलीयते नृणां वर्णाश्रमाचारयुतस्त्रयीमयः। त्रयीमयः अयं धर्मः वेदप्रतिपाद्यो वर्तते। ततः एवञ्च त्रयीमयः वर्णाश्रमाचारयुतः आर्यधर्मः विलीयते, नृणाम् आर्यधर्मः विलीयते इति अन्वयः अत्र। अर्थात् मनुष्याणां सहजरूपेण योऽयम् आर्यधर्मः वर्तते। आर्यधर्मः नाम यज्ञश्रेष्ठधर्मः। श्रेष्ठधर्मः कः? यज्ञादीनाम् आचरणं इत्यादि वैदिकसम्बद्धक्रियाः। स च धर्मः कुत्र प्रतिपादितः? त्रयीमयः वेदप्रतिपाद्यः सः धर्मः। अनन्तरं नृणां वर्णाश्रमाचारयुतः, वर्णाश्रमाचारयुतश्च सः धर्मः। वर्णानाम् आश्रमाणाञ्च कः धर्मः भवति इति वेदः एव वदति। अतः आर्यधर्मे सर्वे एते धर्माः अन्तर्हिताः वर्तन्ते। एवञ्च एतादृश वर्ण आश्रम आचारयुतः, वर्णाचाराः आश्रमाचाराः, तैः युतः अयम् आर्यधर्मः इदानीं प्रलीयते। कदा प्रलीयते इति चेत् राज्ञि नष्टे सति राष्ट्रे आर्यधर्मः विलीयते इत्यर्थः। ततः किं? शुनां कपीनाम् इव च अर्थकामयोः एव अभिनिवेशितः आत्मा तेषां वर्णसङ्करः भविष्यति। यदि राजा न भवति, अस्माकं पालकः कश्चन, दण्डदाता यदि कश्चन न भवति, तर्हि किं भवति? शूनां कपीनाम् इव, कपीनां मध्ये वर्णसङ्करः भवति, शूनां मध्ये वर्णसङ्करः भवति। तद्वदिव अर्थकामयोरेव अभिनिवेशितः आत्मानः। अर्थकामाभिनिवेशित आत्मनां केवलम् अर्थे कामे च अभिनिवेशितः प्रवेशितः आत्मा मनः येषां ते अर्थकामाभिनिवेशितात्मनः तेषाम् अर्थकामाभिनिवेशितात्मनाम् अर्थात् यदा राजा न भवति तर्हि जनानां मनसि किं भवति? केवलं कथमपि अर्थः सम्पादनीयः, कथमपि स्वकीयः कामः पूरणीयः इत्येव इच्छा मनसि जागृति। एवंविध एतादृशी इच्छा यदि जनानां मनसि भवति तर्हि किं कुर्वन्ति? अर्थार्थम्, अर्थार्थं नाम धनार्थं, स्वकीय मनोवांछा प्राप्त्यर्थं वर्णसाङ्कर्यं कुर्वन्ति। तदेव उच्यते तेषां वर्णसङ्करः भविष्यति। अर्थकामाभिनिवेशितात्मनां यथा कपीनां शुनां वर्णसङ्करः भवति, तद्वदिव मनुष्येष्वपि अर्थकामाभिनिवेशितात्मानः भवन्ति जनाः। तदानीं वर्णसङ्करः भवति। भवतु नाम वर्णसङ्करः इति चेत्, यदि वर्णसङ्करः भवति तर्हि सर्वधर्मविलोपनं भवति। यदि
एवञ्च सर्वधर्मविलोपनस्य कारणं कः भवति? भवानेव भवति शृङ्गी इति उच्यते। हे शृङ्गी, भवानेव सर्वधर्मविलोपनस्य कारणं भवति। अतः अस्माकं धर्मनाशप्रयुक्तं यत् पापं जायते तदपि अस्मान् स्पृशति। अतः यदि राजा न भवति, राजानम् उद्दिश्य इदानीं शापं प्रदत्तवान्। त्वया किं कृतं? राजानम् उद्दिश्य भवान् शापं ददौ। अतः यदि राजा नष्टो भवति तर्हि सर्वधर्मविलोपनं भवति। एवञ्च सर्वेषां मनुष्याणां धर्मविलोपनस्य कारणं कः भवति? भवानेव भवति। अतः अस्माकं पापं भवति इति उच्यते। तदार्यधर्मश्च विलीयते नृणां वर्णाश्रमाचारयुतस्त्वयीमयः ततोऽर्थकामाभिनिवेशितात्मनां शुनां कपीनाम् इव वर्णसङ्करः। वर्णसङ्करः अस्माभिः जायते इति तत्र क्रियापदम् अद्याहार्यं क्रियापदं वर्णसङ्करः भविष्यति इत्यर्थः। त्रिविक्रम, समीचीनतया अवगतो वा? आमां स्पष्टं। स्पष्टं सुलभः वर्तते। धर्मपालो नरपतिः स्वतसम्राट् बृहत्श्रवाः साक्षान्महाभागवतः राजर्षिः हयमेधराट् क्षुत्रुट् श्रमान्वितः दीनः न एवं नैव अस्मत्शापम् अर्हति तदपि उच्यते। पुनः शमीक ऋषिः स्वकीयपुत्रं प्रति वदति। सः नरपतिः परीक्षित् राजा वर्तते किल, सः राजा परीक्षित् धर्मपालः, सर्वदा धर्मं पालयति स्म। धर्मपालः सः स तु सम्राट् वर्तते। बृहत्श्रवाः अर्थात् विस्तृत यशाः। विस्तृत यशाः अर्थात् तस्य यशः समग्र भूमण्डले विस्तृतं वर्तते। तादृश विस्तृत यशाः सन्ति, यशाः वर्तते अयं राजा। अतः सम्राट् बृहत्श्रवाः अनन्तरं साक्षान् महाभागवतः। साक्षात् अर्थात् साक्षात् इति कुतः उच्यते? यङ्कमपि पुरुषं स्वीकृत्य अस्माभिः तस्य प्रशंसनार्थं अयं महाभागवतो वर्तते इति प्रशंसा क्रियते। मिथ्या प्रशंसा किञ्चित् आचर्यते, अधिकतया अस्माभिः उत्प्रेक्ष्य एवम् उच्यते। परन्तु इदानीं तथा नास्ति। अयं राजा साक्षात् महाभागवतः। अतः साक्षात् महाभागवतः उपचारेण न उच्यते, अनुपचारेण सत्यमेव अयं राजा साक्षात् महाभागवतः। महाभागवतो वर्तते, भगवन्निष्ठः वर्तते, राजर्षिः अस्ति। अनन्तरं हयमेधराट् बहुवारम् अश्वमेधयागं कृतवान्, अतः अश्वमेधयाजी वर्तते। एतादृशः मम तिरस्कारं कृतवान्, अपमानं कृतवान्। कुतः इति चेत् क्षुत्रुट् श्रमान्वितः। तत्काले तस्य क्षुत् बाधते। क्षुधा बाधितः, श्रमेण आवृतः, अनन्तरं तृट् तदपि तृषा पीडितः, श्रमेण बाधितः, अनन्तरं क्षुत्व्याम् आलिङ्गितः, आवृतः। अतः सः दीनः। यः कोऽपि पुरुषः तथा करोति
तादृशदीनः सः। अतः क्षुत्पिपासादिना अस्मदाश्रमम् आगतः। अर्घ्यादिना अस्माभिः पूज्य एव आसीत्, परन्तु न शापार्हः सः, परन्तु अस्माभिः शापं प्रदत्तं वर्तते। असदाचरितम् अस्माभिरेव, तेन न। धर्मपालो नरपतिः सतु सम्राट् बृहत्सवाः साक्षान् महाभागवतो राजर्षिः अयमेधराट्। बृहत्सवाः क्षुत् तृट् श्रमान्वितः दीनः आसीत्, नैवम् अस्मत्शापम् अर्हति। अतः अस्मत्शापं न अर्हति, अस्मत्शापयोग्यो न राजा, परन्तु अस्माभिः इदानीं शप्तो वर्तते इति शमीकऋषिः शृङ्गिनं प्रति इदानीं सर्वं वदति। स तु बालकः किमपि न जानाति, किं कर्तव्यता, मूढः क्रुद्धः साक्षादेव शापं दत्तवान्। अनन्तरम् उच्यते, अनन्तरं किं वर्तते भवतां पुस्तके? कः श्लोकः? अपापेषु स्वभृत्येषु बलेन अपापेषु स्वभृत्येषु बालेन अपक्वबुद्धिना, तदेव उच्यते इदानीम्। अपापेषु स्वभृत्येषु बालेन अपक्वबुद्धिना पापं कृतं तत् भगवान् सर्वात्मा क्षन्तुमर्हति। इदानीम् उच्यते सर्वात्मा वर्तते, सर्वान्तर्यामी वर्तते नारायणः। अतः सः नारायणः सर्वान्तर्यामी वर्तते। यस्मिन् प्रदेशे अयं बालकः राजानं शप्तवान् तस्मिन् प्रदेशेऽपि नारायणः वर्तते, श्रीकृष्णः अस्ति। अतः श्रीकृष्णः एतत् सर्वं दृष्टवान्, जानाति च भगवान् नारायणः। अतः बालेन स्वभृत्येषु कृतं तत्पापं क्षन्तुम् अर्हति। बालेन अयं बालकः, तदेव उच्यते अपापेषु स्वभृत्येषु बालेन। कीदृशः अयं बालः? अपक्वबुद्धिना, तस्य बुद्धिः न पक्ता वर्तते। अतः पक्वीभूता न, अपक्ता अस्ति। अतः विमृश्य किं करणीयम् इति विमर्शनशक्तिहीनः सः। अपक्वबुद्धिना बालेन अपापेषु स्वभृत्येषु पापं कृतं तद् भगवान् सर्वात्मा नारायणः स एव सर्वात्मा वर्तते, सर्वत्र वर्तते। अतः सः क्षन्तुमर्हति। अर्थात् इदानीं शमीकः भगवन्तं प्रार्थयते, किं मम पुत्रस्य अपराधः सोढव्यः, क्षन्तव्यः इति स्वपुत्रपरतः शमीकऋषिः भगवन्तं प्रार्थयति। तिरस्कृता विप्रलब्धाः शप्ताः क्षिप्ताः हृताः अपि नास्य तत्प्रतिकुर्वन्ति तद्भक्ताः प्रभवोऽपि। अयं श्लोकः समीचीनः। तदुच्यते इदानीं भगवद्भक्तानाम् आचरणं कथं भवति? भगवद्भक्तानाम् आचरणम्, अयं राजा, अयं परीक्षित् साक्षात् भगवद्भक्तः। अतः तस्य इदानीं स्वभावः कथमस्ति, सः किं पर्यालोचयति? मां शप्तवान् वर्तते अयं बालः इति ज्ञात्वा अनन्तरं किं करोति सः? एतत् सर्वम् उच्यते। तिरस्कृताः भक्ताः किं कुर्वन्ति? तद्भक्ताः साक्षात् भगवद्भक्ताः तिरस्कृताः, अन्यैः तिरस्कृताः अपि, अन्यैः तिरस्कृताः, विप्रलब्धाः, वञ्चिताः, शप्ताः, शापेन ग्रस्ताः,
क्षिप्ताः ताडिताः अथवा भक्ताः क्षिप्ताः अपि क्षिप्ताः नाम अधिक्षिप्ताः तिरस्कृताः इत्येव अर्थः बहुधा निन्दनं कुर्वन्ति अधिक्षेपः नाम निन्दनं तादृश निन्दिताः अपि अन्यैर्निन्दिताः अपि अधिक्षिप्ताः अपि हताः अपि हताः नाम सम्यक् ताडिताः अपि अपि शब्दः प्रत्येकम् अपि सम्पद्यते सम्भवोऽपि तद्भक्ताः प्रभवोऽपि ते असमर्थाः न प्रतिकर्तुं समीचीनतया ते शक्ताः शक्ताः अपि प्रतिकर्तुं समर्थाः अपि इदानीं शापं प्रति प्रतिशापं कर्तुं शक्यते राज्ञः परीक्षित् वर्तते किल तस्य सामर्थ्यम् अतीव वर्तते सः बालकम् उद्दिश्य अथवा शमीकऋषिम् उद्दिश्य प्रतिशापं कर्तुमपि सः समर्थः अथवा दण्डयितुं समर्थः यत्किमपि कर्तुं सः समर्थो वर्तते अथापि प्रभवः अपि समर्थाः अपि प्रतिशापं कर्तुं वा तद्भक्ताः हरेः भक्ताः तस्य हरेः भक्ताः अस्य तिरस्कारादि कर्तुः तत्तिरस्कारादि उद्दिश्य तदेव उच्यते तत्तिरस्कारादि उद्दिश्य न तत्प्रतिकुर्वन्ति कदापि प्रतीकारं नैव कुर्वन्ति सहन्ते केवलं स्वीकुर्वन्ति यद्यपि अनेन राज्ञा महान् अपकारः नैव समाचरितः स्थितिः एवम् आसीत् तदानीं कश्चन प्रसङ्गः दुरवगाहः सः प्रसङ्गः तदानीं समागतः शुत्रुभ्यां बाधितः सः किं कर्तव्यता मूढः अतः एवं कृतवान् तदर्थं मरणं भवेत् इति शापं कर्तुं मरणं भवेत् इति शापं पुनः न देयम् आसीत् तदेव उच्यते तत्प्रतिकर्तुमपि अयं राजा समर्थः तथापि नास्य तत्प्रतिकुर्वन्ति अस्य न प्रतिकुर्वन्ति तत् न प्रतिकुर्वन्ति प्रतिशापं वा दण्डनादिकं वा ताडनादिकं वा तिरस्कारं वा वञ्चनं वा नैव समर्थाः तद्भक्ताः नैव कुर्वन्ति इति पुत्रकृताघेन सः अनुतप्तः महामुनिः स्वयं विप्रकृतो राज्ञा नैवाघं तदचिन्तयत् तदेव उच्यते इति पुत्रकृताघेन सः अनुतप्तः पुत्रेण योऽयं यत् पापं समाचरितं तेन पापेन इदानीं तप्तो वर्तते अयं शमीकः सः अनुतप्तः अत्यन्तं तप्तः सन् प्रामाणिकः सः तप्तः सन् महामुनिः स्वयं विप्रकृतः राजा शमीकऋषिं प्रति तिरस्कारं कृतवान् मृतं सर्पं तदुपरि प्रक्षिप्तवान् तत्सर्वं ज्ञातवान् ज्ञात्वापि विप्रकृतः राज्ञा तिरस्कृतः अथवा अवमानितः अयं मुनिः तथापि नैव अघं तदचिन्तयत् तेन किञ्चिदपि पापं नैव समाचरितम् इत्येव वदति अयं महामुनिः तेन मां प्रति यत् पापं समाचरितं तद् अतीव घोरं वर्तते अतः हे पुत्र त्वया यत् शप्तं वर्तते तदत्यन्तं समीचीनम् इति स्वपुत्रशापं कदापि नैव समर्थितवान् राज्ञा पापमेव न कृतम् इति वदति इदानीं प्रसङ्गः तथा आसीत्
प्रसंगेन बाधितः तथा आचरितवान्। यः कोऽपि पुरुषः क्षुत्रुभ्यां यदि बाधितो भवति तदानीं तस्य विवेकशक्तिः विवेकबुद्धिः नष्टा भवति। तदानीं यत्किमपि यः कोऽपि यत्किमपि करोत्येव। अतः राजा अपि कृतवान्। विशेषरूपेण राज्ञा किम् अपराधं वर्तते, अतः तेन पापं नैव समाचरितम् इत्येव अचिन्तयत्। नैवाघं तदचिन्तयत्। सः अघं पापं कृतवान् इति नैव अचिन्तयत्। सः साधवः प्रायशः लोके परैः द्वन्द्वेषु योजिताः न व्यथन्ति न हृष्यन्ति यत आत्मा अगुणाश्रयः। तदेव उच्यते। प्रायः साधूनाम् अयं स्वभावः वर्तते। कः स्वभावः? द्वन्द्वेषु योजिताः, सुखदुःखेषु योजिताः। कदाचित् सुखमनुभवन्ति, कदाचित् दुःखमनुभवन्ति। सुखदुःखे समये कृत्वा लाभालाभो जया जयो इति वर्तते। सुखमपि भवति दुःखमपि भवति संसारे। एवञ्च द्वन्द्वेषु सुखदुःखादिषु योजिताः संगमिताः के साधवः यथास्थित वस्तुदर्शिनः। सः ते कीदृशाः? ते यथास्थित वस्तुदर्शिनः। ते किं कुर्वन्ति? न व्यथन्ति। योजिताः प्रायशः लोके न व्यथन्ति न हृष्यन्ति। व्यथामपि नैव अनुभवन्ति। यदि सुखं भवति तर्हि हर्षोद्रेकं न प्रकटयन्ति। हर्षेण हर्षस्य उद्रेकं नैव अनुभवन्ति। यदि दुःखमागच्छति भगवता दत्तं वर्तते इदं दुःखं। भागवते सप्तमस्कन्धे तदेव उक्तं। यथा दुःखम् अयत्नतः इति प्रह्लादः वदति। यथा दुःखम् अयत्नतः सुखं मे स्यात् इति सुखस्य संपादनार्थं विशेषरूपेण यत्नः अस्माभिः नैव समाचरणीयः। कुतः इति चेत् यः कोऽपि पुरुषः मम अतीव महत् दुःखं भवेत् इति किं प्रयत्नं करोति? न करोति। तथापि दुःखं न बाधते वा तं पुरुषम् अवश्यं दुःखेन बाधितो भवति। तेन नैव इच्छितः, तेन नैव इष्टः सः, तेन नैव इष्टं तद् दुःखम्, अथापि दुःखेन बाधितो भवति किल। तद्वदेव प्रयत्नेन विनापि भगवान् यदा इच्छति तदा अस्माकं साक्षात् विना प्रयत्नं साक्षात् सुखम् आगच्छति। अतः सुखार्थं विशेषरूपेण अस्माभिः यत्नः नैव समाचरणीयः। दुःखं प्रति यत्नः समाचर्यते वा? नैव समाचर्यते। अथापि दुःखम् आगच्छति किल। एवञ्च यथा दुःखम् अयत्नतः विना प्रयत्नं यथा दुःखम् आगच्छति तथैव सुखमपि आगच्छति। अतः बहु क्लेशमनुभूय सुखार्थम् अस्माभिः यत्नः नैव करणीयः। तदेव उच्यते। अतः ते न व्यथन्ति न हृष्यन्ति। यतः कुतः एवं कुर्वन्ति इति चेत् यतः आत्मा अगुणाश्रयः इति उक्तम्। गुणस्य अगुणस्य दोषस्य च आत्मा कर्ता जीवः स्वयमेव आश्रयः। स्वयमेव कर्ता आत्मा कर्ता जीवः गुणस्य अगुणस्य तत्र वर्तते। यथा आत्मा अगुणाश्रयः अर्थात् गुणस्य अगुणस्य दोषस्य च आत्मा कर्ता जीवः स्वयमेव आश्रयः। यतः तस्मात् ज्ञातं वा अत्र किमुच्यते इति? यतः गुणः कुत्र भवति? किं स्तम्भे भवति वा गुणः? न भवति। किं भित्तौ भवति वा?
गुणः अगुणो वा दुःखं वा सुखं वा किम् अस्माकं गृहम् अनुभवति वा नैव जडपदार्थाः नैव अनुभवन्ति अतः गुणाश्रयः कः जीवः आचार्य अगुणा गुण नाम किम् अत्र गुण गुणः नाम औदार्यादिकम् औदार्यं सौन्दर्यं एतादृश गुणाः एतादृशानां गुणानाम् आश्रयः कः भवति जीवः भवति औदार्यं जीवः भवति अगुणस्य आश्रयः कः जीवः एव दोषस्य आश्रयः कः जीवः एव एवञ्च आत्मा अगुणाश्रयः वर्तते आत्मा एव भवेत् अन्यः कोऽपि न भवति अतः एवं चिन्तयन्ति आत्मानम् उद्दिश्य ज्ञानिनः साधवः एवं चिन्तयन्ति कदाचित् अस्माभिः दोषः समाचर्यते पद्मावती ज्ञातं वा अज्ञातं वा अस्माभिः किञ्चित् दोषम् अस्माभिः कृतं भवति ओके कदाचित् दोषं कुर्मः वयम् एवञ्च दोषस्य आश्रयः कः अयं जीवः भवति कुतो वा दोषः त्वया समाचरितः इति चेत् किं करणीयं पूर्वजन्म कृतं हि कर्म अस्मिन् जन्मनि एवं सम्पद्यते अस्मिन् जन्मनि एतत् सर्वं तत्कर्म एव प्रापयते अस्माकं प्रति अतः दोषाः कदाचित् भवन्ति गुणाः सद्गुणाः कदाचित् आविर्भवन्ति अतः दोषस्य गुणस्य वा आश्रयः भवति अयं कर्ता जीवः अतः तस्मिन् विषये चिन्ता न भवेत् मया अपराधः कृतः कदाचित् प्रसङ्गवशात् अपराधः अस्माभिः आचरितो वर्तते अतः विशेषरूपेण दुःखं न भवेत् अस्माकं प्रति अनन्तरं कदाचित् अस्माभिः बहुजनानां कृते उपकारः क्रियते सर्वे प्रशंसां कुर्वन्ति तदानीं पुनः तत्र विशेषरूपेण हर्षः न भवेत् एवञ्च दुःखं वा सुखं वा यदा भवति तदानीं हर्षो वा अहर्षो वा न भवेत् इति उच्यते साधवप्रायशो लोके परैर्द्वन्द्वेषु योजिताः तदेव उच्यते अतः अयं परीक्षित् वर्तते राजा वर्तते किल सः इदानीं दुःखितः दुःखम् अनुभूतः परन्तु तदर्थं शापं स्वीकृतवान् परन्तु तदर्थं प्रतिशापं कर्तुम् अयं समर्थः यद्यपि तथापि शृङ्गिणम् उद्दिश्य प्रतिशापं नैव दत्तवान् यतः गुणाः दोषाः सर्वे आत्मनि एव वर्तन्ते इति ज्ञात्वा न हृष्यन्ति न व्यथन्ति अतः व्यथामपि न प्रदर्शयन्ति हर्षमपि न प्रदर्शयन्ति साधवः तद्भक्ताः इति एतावदुक्तं शमीक ऋषिणा इति श्रीमद्भागवते प्रथमस्कन्धे 18 अध्यायः 19 अध्यायः सूत उवाच महीपतिस्त्वत तत्कर्म गर्ह्यं विचिन्तयन् आत्मकृतं सुदुर्मनाः अहो मया नीचमनार्यवत्कृतं निरागसि ब्रह्मणि गूढतेजसि राजा तस्मात् प्रदेशादागत्य गृहमागतवान् तस्य मनसि महती चिन्ता वर्तते अतः सूत उवाच तदेव सूतः वदति महीपतिस्त्वत तत्कर्म गर्ह्यं विचिन्तयन्
यदात्मकृतं कर्म वर्तते मृतं सर्पं ऋषेः अंशोपरि अहं निक्षिप्तवान् इति एतत् कर्म अत्यन्तं गर्ह्यं गर्हणार्हं वर्तते इति आत्मकृतं गर्ह्यं तत्कर्म पुनः पुनः आलोचयति कुतो वा मया एतदाचरितम् यद्यपि क्षुत्रुभ्याम् अहं बाधितः अथापि तदेव उच्यते अथापि गूढतेजसि तस्य ऋषेः तेजः गूढं वर्तते तादृश गूढं तेजः यस्य सः गूढतेजाः तस्मिन् गूढतेजसि ब्रह्मणे ब्राह्मणे निरागसी किमपि मां प्रति अपराधं न कृतवान् सः असम्प्रज्ञातसमाधिमध्ये स्थितः अतः मम वचनानि न श्रुतवान् अतः सः पानी जलादिकं न दत्तवान् तेन किमपराधं नैव किञ्चिदपि अपराधं कृतवान् सः अथापि अहं पुनः मृतं सर्पस्य कुणपम् अहं तदुपरि निक्षिप्य महत्पापं मयैव आचरितं सः मुनिः किमपि दुष्कर्म न कृतवान् अपराधं न कृतवान् अथापि तं प्रति मया दुष्कर्म आचरितम् इति व्यथाम् अनुभवन् वर्तते अचिन्तयतु निरागसि दोषरहिते पापरहिते ब्राह्मणे गूढतेजसि तस्मिन् अहो मया नीचम् अनार्यवत् कृतम् अनार्यपुरुषः यथा दुष्टपुरुषः यथा पापमाचरति कारणं विना यथा पापमाचरति तदिव अहमपि किञ्चिदपि कारणं नास्ति अथापि अहं तस्मिन् ब्राह्मणे मया पापमाचरितम् धिगस्तु मां ममैव धिक्कारः इति स्वयमेव आत्मानम् उद्दिश्य धिगस्तु इति सः वदति महीपतिस्त्वत तत्कर्मगर्ह्यं विचिन्तयन् आत्मकृतं दुर्मनाः सुदुर्मनाः तदपि वर्तते आत्मकृतं सुदुर्मनाः इति अतः इदानीम् अनन्तरं किं वर्तते विचिन्तयन् सुदुर्मनाः सुदुर्मनाः इत्यस्य अर्थः कः इत्यचेत् सुदुःखितमनाः अत्यन्तं दुःखितः इदानीं सः दुःखितमनाः सः आत्मानमेव निन्दति अयं राजा हरये नमः श्रीकृष्णार्पणमस्तु हरे नमः हरये नमः हरये नमः।